नमः ओम स्कंदगजाय नमः ओम अव्ययाय नमः ओम पूताय नमः ओम दक्षाय नमः ओम अध्यक्षाय नमः ओम द्विजप्रियाय नमः ओम अग्निगर्भच्छिदे नमः ओम इन्द्रश्रीप्रदाय नमः ओम वाणीप्रदाय नमः ओम अव्ययाय नमः ओम सर्वसिद्धिप्रदाय नमः ओम शर्वतनयाय नमः ओम शर्वरीप्रियाय नमः ओम सर्वात्मकाय नमः ओम सृष्टिकर्त्रे नमः ओम देवाय नमः ओम अनेकार्चिताय नमः ओम शिवाय नमः ओम शुद्धाय नमः ओम बुद्धिप्रदाय नमः ओम शांताय नमः ओम ब्रह्मचारिणे नमः ओम गजाननाय नमः ओम दैवात्रेयाय नमः ओम मुनिस्तुत्याय नमः ओम भक्तविघ्नविनाशकाय नमः ओम एकदन्ताय नमः ओम चतुर्बाहुवे नमः ओम चतुराय नमः ओम शक्तिसंयुताय नमः ओम लंबोदराय नमः ओम शूर्पकर्णाय नमः ओम हरये नमः ओम ब्रह्मविदे नमः ओम उत्तमाय नमः ओम कालाय नमः ओम गृहपतये नमः ओम।